कक्काररूपाय करत्तपाशसृणिक्षुपुष्पाय कलेश्वराय काकोदरस्रग्विलसद्गलाय कामेश्वरायास्तु न ते सहस्रम्। कनत्सुवर्णाभजटाधराय सनत्कुमारादिसुनिडिताय नमत्कलादानधुरन्धराय कामेश्वरायास्तु न ते सहस्रम्। कराम्बुजातं हृदिमावधूतप्रवालगर्वाय दयामयाय दारिद्र्यदावामृतविष्टये ते कामेश्वरायास्तु न ते सहस्रम्। कल्याणशैलेषुधये हि राजगुणाय लक्ष्मीधवसाय काय पृथ्वीरथायागमसन्धवाय कामेश्वरायास्तु न ते सहस्रम्। कल्याय बल्याशरसङ्घभेदितुल्या न सन्तेव हि यस्य लोके शल्यापहर्त्रै विनतस्य तस्मै कामेश्वरायास्तु न ते सहस्रम्। कान्ताय शैलाधिपते सुताया धटोद्भवात्रेयमुखार्चिताय अघोघविध्वंसन पण्डिताय कामेश्वरायास्तु न ते सहस्रम्। कामारये काङ्क्षितदाय शीघ्रं त्रात्रे सुराणां निखिलाद्भयाच्च चलत्फणीन्द्रश्रितकन्धराय कामेश्वरायास्तु न ते सहस्रम्। कालान्तकाय प्रणतार्तिहनत्रे तुलाविहीनास्य सरोरुहाय निजाङ्गसौन्दर्यजिताङ्गजाय कामेश्वरायास्तु न ते सहस्रम्। कैलासवासादरमानसाय कैवल्यदाय प्रणतव्रजस्य पदाम्बुजानम्रसुरेश्वराय कामेश्वरायास्तु न ते सहस्रम्। हतारिषट्कैरनुभूयमान निजस्वरूपाय निरामयाय निराकृतानेकविधामयाय कामेश्वरायास्तु न ते सहस्रम्।